रूपमस्येह न रूपमस्येह न रूपमस्येह तथोपलभ्यते ततोपलभ्यते ततोपलभ्यते नान्तो न चादिर् नान्तो न चादिर् नान्तो न चादिर् न च सम्प्रतिष्ठा न च सम्प्रतिष्ठा न च सम्प्रतिष्ठा अश्वत्थमेनम् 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 सुविरूढमूलम् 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 असङ्गशस्त्रेण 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 दृढेन चित्वा दृढेन चित्वा दृढेन चित्वा न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनम् सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा. The real form of this tree cannot be perceived. No one can understand where it ends, where it begins, or where its foundation is. But with determination, one must cut down this tree, strongly rooted tree, with the weapon of detachment.